हरिघ्नेशेभ्यो नमस्ताय शान्ताय च नमः गोप्याय च वृधे च नमस्ताय च नमः हिरण्याय च प्रपत्याय च नमो रक्षाय च घोष्याय च नमस्तल्प्याय च गिर्याय च नमो हृदजाय च निवेद्याय वृक्षे कुशपिञ्जरा नीलग्रीवा विलोहिताः एकधुसहस्रयोजने वधन्वानि तन्मसि जे भूतानामधिपतयो विशिखासहस्रवर्तिनः एकधुसहस्रयोजने वधन्वानि तन् दश प्रदेशेर्दशोदेशेर्दशोर्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो रोहित नमस्ते अस्तु भगवः जास्ते सहस्रघोरेतयोऽन्यमस्मन् निमपन्